अमरकोशः। यस्य ज्ञानदया सिन्धोरगाधस्य अनघा गुणाः सेव्यतामक्षयो धीराः सश्रियै चामृताय च समाहृत्यान्यतन्त्राणि संक्षिप्तैः प्रतिसंस्कृतैः सम्पूर्णमुच्यते वर्गैर्नामलिङ्गानुशासनम्। प्रायशो रूपभेदेन साहचर्याच्च कुत्रचित् स्त्रीपुन्नपुंसकं ज्ञेयं तद्विशेषविधेः क्वचित् भेदाख्यानाय न द्वन्द्वो नैकशेषो न सङ्करः कृतोऽत्र भिन्नलिङ्गानामनुक्तानां क्रमादृते त्रिलिङ्ग्यान् त्रिष्विति पदं मिथुने तु द्वयोरिति निषिद्धलिङ्गं शेषार्थं त्वन्ताथादिन पूर्वभाक्। अथ द्वितीयकाण्डम्। वर्गाः पृथ्वीपुरक्ष्माभृग्वनौषधिमृगादिभिः नृब्रह्मक्षत्रविट्शूद्रैः साङ्गोपाङ्गैरिहोदिताः। अथ भूमिवर्गः। भूर्भूमिरचलानन्ता रसा विश्वं स्थिरा धरा धरित्री धरणिः क्षोणिर्ज्याकाश्यपी क्षितिः सर्वं सहा वसुमती वसुधोर्वी वसुन्धरा गोत्राकुः पृथिवी पृथ्वी क्ष्मावनिर्मेदिनी मही गोत्राकुः पृथिवी पृथ्वी क्ष्मावनिर्मेदिनी मही विपुला गह्वरी धात्री गौरिला कुम्भिनी क्षमा भूतधात्री रत्नगर्भा जगती सागराम्बरा मृन्मृत्तिका प्रशस्ता तु मृत्सा मृत्स्ना च मृत्तिका उर्वरा सर्वसस्याढ्या स्यादूषः क्षारमृत्तिका ऊषवानूषरोद्वावप्यन्यलिङ्गौ स्थलं स्थली समानौ मरुधन्वानौ द्वेखिला प्रहते समे त्रिष्वथो जगती लोको विष्टपं भुवनं जगत् लोकोऽयं भारतं वर्षं शरावत्यास्तु योऽवधेः देशः प्राग्दक्षिणः प्राच्य उदीच्यः पश्चिमोत्तरः प्रत्यन्तो म्लेदेशस्यान्मध्यदेशस्तु मध्यमः आर्यावर्तः पुण्यभूमिर्मध्यं विन्ध्य हिमालयोः निवृज्जनपदो देशविषयौ तूपवर्तनम् त्रिष्वागोष्ठान्नडप्राये नड्वान्नड्वल इत्यपि कुमुद्वान् कुमुदप्राये वेतस्वान् बहुवेतसे शाद्वलशादहरिते सजम्बाले तु पङ्किलः जलप्रायमनूपं स्यात् पुंसि कच्छस्तथाविधः स्त्री शर्करा शर्करिलः शार्करः शर्करावति देश एवादिमावेव मुन्नेयास्सिकतावति देशो नद्यम्बु सम्पन्नव्रीहि पालितः स्यान्नदी मातृको देव मातृकश्च यथाक्रमम् सुराज्ञिदेशे राजन्वान् सत्ततोऽन्यत्र राजवान् गोष्ठं गोस्थानकं तत्तु गौष्ठीनं भूतपूर्वकम्। पर्यन्तभूः परिसरः सेतुरालौ स्त्रियां पुमान् वामलूरश्च नाकुश्च वल्मीकं पुन्नपुंसकम् अयनौ वर्त्म मार्गाध्वपन्थानः पदवीसृतिः सरणिः पद्धतिः पद्यावर्तन्येकपदीति च अतिपन्थाः सुपन्थाश्च सत्पथश्चार्चिते ध्वनि व्यध्वो दुरध्वो विपथः कदध्वाकापथः समाः अपन्थास्त्वपथन्तुल्ये शृङ्गाटकचतुष्पथे प्रान्तरं दूरशून्योऽध्वा कान्तारं वर्त्मदुर्गमम् गव्यूतिस्त्रीक्रोशयुगं नल्वः किष्कुचतुश्शतम् घण्टापथः संसरणं तत्पुरस्योपनिष्करम् द्यावा पृथिव्यौ रोदस्यौ द्यावा भूमी च रोदसी दिवस्पृथिव्यौ गञ्जातु रुमास्याल्लवणाकरः इति भूमिवर्गः। पुरवर्गः पूस्त्री पुरी नगर्यौ वा पत्तनं पुटभेदनं स्थानीयन्निगमोऽन्यत्तु यन्मूलनगरात् पुरम् तच्छाखानगरं वेशः वेश्या जनसमाश्रयः आपणस्तु निषद्यायां विपणिः पण्यवीथिका रथ्या प्रतोली विशिखा स्याच्च यो वप्रमस्त्रियां प्राकारो वरणः सालः प्राचीनं प्रान्ततो वृतिः भित्तिस्त्रीकुड्यमेडूकं यदन्तर्न्यस्तकीकसं गृहं गेहोदवसितं वेश्मसद्मनिकेतनं निशान्तं वस्त्यसदनं भवनागारमन्दिरं गृहाः पुंसि च भूम्न्येव निकाय्यनिलयालयाः धिष्ण्यमोको निवसनं स्थानावसथवास्तु च संस्त्यायमुटजन्धाम निवेशः शरणं क्षयः वासः कुटीद्वयोः शाला सभा सञ्जवनन्त्विदम् चतुःशालं मुनीनान्तु पर्णशालोटजोस्त्रियां चैत्यमायतनन्तुल्ये वाजिशाला तु मन्दुरा आवेशनं शिल्पिशाला प्रपापानीयशालिका मठश्छात्रादिनिलयः गञ्जातु मदिरागृहं गर्भागारं वासगृहम् अरिष्टं सूतिकागृहं कुट्टिमोस्त्रीनिबद्धा भूः चन्द्रशाला शिरोगृहं वातायनङ्गवाक्षोऽथ मण्डपोऽस्त्रीजनाश्रयः हर्म्यादिधनिनां वासः प्रासादो देवभूभुजां सौधोस्त्रीराजसदनम् उपकार्योपकारिका। स्वस्तिकः सर्वतो भद्रः। स्वस्तिकः सर्वतो भद्रः। स्वस्तिकः सर्वतो भद्रः। नन्द्यावर्तादयोऽपि च। नन्द्यावर्तादयोऽपि च। नन्द्यावर्तादयोऽपि च। विच्छन्दकः प्रभेदा हि भवन्तीश्वरसद्मनाम्। भवन्तीश्वरसद्मनां भवन्तीश्वरसद्मनां। स्त्र्यगारं स्त्र्यगारं भूभुजामन्तः पुरं स्यादवरोधनम्। त्र्यगारं भूभुजामन्तः पुरं स्यादवरोधनम्। स्त्र्यगारं भूभुजामन्तः पुरं स्यादवरोधनम्। शुद्धान्तश्चावरोधश्च। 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 स्यादट्टः क्षौममस्त्रियाम्। स्यादट्टः क्षौममस्त्रियाम्। स्यादट्टः क्षौममस्त्रियाम्। प्रघाणप्रघणालिन्दा। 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 बहिर्द्वारप्रकोष्ठके। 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 गृहावग्रहणी देहल्यङ्गणं च त्वराजिरे। गृहावग्रहणी देहल्यङ्गणं च त्वराजिरे। गृहावग्रहणी देहल्यङ्गणं च त्वराजिरे। अधस्ताद्दारुणिशिला। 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 नासादारूपरिस्थितम्। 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 प्रच्छन्नमन्तर्द्वारं स्यात्। प्रच्छन्नमन्तर्द्वारं स्यात्। प्रच्छन्नमन्तर्द्वारं स्यात्। पक्षद्वारं तु पक्षकम्। पक्षद्वारं तु पक्षकम्। पक्षद्वारं तु पक्षकम्। वलीकनिध्रे पटलप्रान्तेऽथ पटलञ्छदिः। वलीकनिध्रे पटलप्रान्तेऽथ पटलञ्छदिः। वलीकनिध्रे पटलप्रान्तेऽथ पटलञ्छदिः। गोपानसीतु वलभी। गोपानसीतु वलभी। गोपानसीतु वलभी। छादने वक्रदारुणि। छादने वक्रदारुणि। छादने वक्रदारुणि। कपोतपालिकायान्तु। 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 विटङ्कं पुन्नपुंसकम्। विटङ्कं पुन्नपुंसकम्। विटङ्कं पुन्नपुंसकम्। स्त्रीद्वार्द्वारं प्रतीहारः। स्त्रीद्वार्द्वारं प्रतीहारः। स्त्रीद्वार्द्वारं प्रतीहारः। स्याद्वितर्दिस्तु वेदिका। स्याद्वितर्दिस्तु वेदिका। स्याद्वितर्दिस्तु वेदिका। तोरणो स्त्री बहिर्द्वारम्। तोरणो स्त्रीबहिर्द्वारम्। तोरणो स्त्रीबहिर्द्वारम्। पुरद्वारं तु गोपुरम्। पुरद्वारं तु गोपुरम्। पुरद्वारं तु गोपुरम्। कूटं पूर्द्वारि यद्धस्ति नखस्तस्मिन्नथ त्रिषु। कूटं पूर्द्वारि यद्धस्ति नखस्तस्मिन्नथ त्रिषु। कूटं पूर्द्वारि यद्धस्ति नखस्तस्मिन्नथ त्रिषु। कपाटमररन्तुल्यः। तुल्ये इति भवति वा भगिनि? ओ अस्तु, धन्यवादः। कपाटमररन्तुल्ये। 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 तद्विष्कम्भोर्गलन्नना। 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 आरोहणं स्यात् सोपानम्। आरोहणं स्यात् सोपानम्। आरोहणं स्यात् सोपानम्। निःश्रेणिस्त्वधिरोहिणी। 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 सम्मार्जनी शोधनी स्यात्। सम्मार्जनी शोधनी स्यात्। सम्मार्जनी शोधनी स्यात्। सङ्करो वकरस्तथा। सङ्करो वकरस्तथा। सङ्करो वकरस्तथा। क्षिप्ते मुखं निःसरणम्। क्षिप्ते मुखं निःसरणम्। क्षिप्ते मुखं निःसरणम्। सन्निवेशो निकर्षणम्। सन्निवेशो निकर्षणम्। सन्निवेशो निकर्षणम्। समौ संवसथ ग्रामौ। समौ संवसथ ग्रामौ। समौ संवसथ ग्रामौ। वेश्मभूर्वास्तुरस्त्रियाम्। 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 ग्रामान्त उपशल्यं स्यात्। ग्रामान्त उपशल्यं स्यात्। ग्रामान्त उपशल्यं स्यात्। सीम सीमे स्त्रियामुभे। सीम सीमे स्त्रियामुभे। सीम सीमे स्त्रियामुभे। घोष आभीरपल्ली स्यात्। घोष आभीरपल्ली स्यात्। घोष आभीरपल्ली स्यात्। पक्कणः शबरालयः। पक्कणः शबरालयः। पक्कणः शबरालयः। धन्यवादः भगिनी। द्वितीयकाण्डः। So today वर्गः। महीध्रे शिखरिक्ष्माभृदहार्यधरपर्वताः। महीध्रे शिखरिक्ष्माभृदहार्यधरपर्वताः। महीध्रे शिखरिक्ष्माभृदहार्यधरपर्वताः। अद्रिगोत्रगिरिग्रावाचलशैलशिलोच्चयाः। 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 लोकालोकश्चक्रवालः। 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 त्रिकूटस्त्रिककुत्समौ। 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 अस्तस्तु चरमक्ष्माभृद्। अस्तस्तु चरमक्ष्माभृत्। अस्तस्तु चरमक्ष्माभृत्। उदयः पूर्वपर्वतः। उदयः पूर्वपर्वतः। उदयः पूर्वपर्वतः। हिमालयोऽद्रिराजः स्यात्। हिमालयोऽद्रिराजः स्यात्। हिमालयोऽद्रिराजः स्यात्। मलयश्चन्दनालयः। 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 हिमवान्निषधो विन्ध्यः। हिमवान्निषधो विन्ध्यः। हिमवान्निषधो विन्ध्यः। माल्यवान् पारियात्रिकः। माल्यवान् पारियात्रिकः। माल्यवान् पारियात्रिकः। गन्धमादनमन्ये च। गन्धमादनमन्ये च। गन्धमादनमन्ये च। हेमकूटादयो नगाः। हेमकूटादयो नगाः। हेमकूटादयो नगाः। पाषाणप्रस्तरग्रावोपलाश्मानः शिलादृशत्। पाषाणप्रस्तरग्रावोपलाश्मानः शिलादृशत्। पाषाणप्रस्तरग्रावोपलाश्मानः शिलादृशत्। कूटोस्त्रीशिखरं शृङ्गम्। कूटोस्त्रीशिखरं शृङ्गम्। कूटोस्त्रीशिखरं शृङ्गम्। प्रपातस्त्वतटो भृगुः। प्रपातस्त्वतटो भृगुः। प्रपातस्त्वतटो भृगुः। कटकोस्त्रीनितम्बोद्रेः। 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 स्नुः प्रस्थः सानुरस्त्रियाम्। स्नुः प्रस्थः सानुरस्त्रियाम्। स्नुः प्रस्थः सानुरस्त्रियाम्। उत्सः प्रस्रवणं वारि प्रवाहो निर्झरो झरः। उत्सः प्रस्रवणं वारि प्रवाहो निर्झरो झरः। उत्सः प्रस्रवणं वारि प्रवाहो निर्झरो झरः। दरीतु कन्दरो वा स्त्री। दरीतु कन्दरो वा स्त्री। दरीतु कन्दरो वा स्त्री। देवखातबिले गुहा। देवखातबिले गुहा। देवखातबिले गुहा। गह्वरं गण्डशैलास्तु। गह्वरं गण्डशैलास्तु। गह्वरं गण्डशैलास्तु। च्युता स्थूलोपला गिरेः। च्युता स्थूलोपला गिरेः। च्युता स्थूलोपला गिरेः। दन्तकास्तु बहिस्तिर्यक् प्रदेशान्निर्गता गिरेः। दन्तकास्तु बहिस्तिर्यक् प्रदेशान्निर्गता गिरेः। दन्तकास्तु बहिस्तिर्यक् प्रदेशान्निर्गता गिरेः। खनिस्त्रियामाकरः स्यात्। खनिस्त्रियामाकरः स्यात्। खनिस्त्रियामाकरः स्यात्। पादाः प्रत्यन्तपर्वताः। पादाः प्रत्यन्तपर्वताः। पादाः प्रत्यन्तपर्वताः। उपत्यकाद्रेरासन्ना। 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 भूमिरूर्ध्वमधित्यका। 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 धातुर्मनःशिलाद्यद्रेः। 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 गैरिकन्तु विशेषतः। गैरिकन्तु विशेषतः। गैरिकन्तु विशेषतः। सुवर्णरौप्यताम्राणि। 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 हरितालं मनःशिला। हरितालं मनःशिला। हरितालं मनःशिला। गौरिकाञ्जनकासीससीसलोहाः सहिङ्गुला। गौरिकाञ्जनकासीससीसलोहाः सहिङ्गुलाः। गौरिकाञ्जनकासीससीसलोहाः सहिङ्गुलाः। गन्धकोभ्रक इत्याद्याः। गन्धकोभ्रक इत्याद्याः। गन्धकोभ्रक इत्याद्याः। धातवो गिरिसम्भवाः। धातवो गिरिसम्भवाः। धातवो गिरिसम्भवाः। निकुञ्जकुञ्जौ वा क्लीबे। निकुञ्जकुञ्जौ वा क्लीबे। निकुञ्जकुञ्जौ वा क्लीबे। लतादिपिहितोदरे। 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 इति शैलवर्गः। इति शैलवर्गः। इति।